कान्तकान्तं सुदुर्लभम्। ॐ गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मम कुरु कल्याणि कान्तकान्तं सुदुर्लभम्। ॐ गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मम कुरु कल्याणि कान्तकान्तं सुदुर्लभम्। ॐ गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मम कुरु कल्याणि कान्तकान्तं सुदुर्लभम्। ॐ गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मम कुरु कल्याणि कान्तकान्तं सुदुर्लभम्। ॐ गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मम कुरु कल्याणि कान्तकान्तं सुदुर्लभम्। ॐ गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मम कुरु कल्याणि कान्तकान्तं सुदुर्लभम्। ॐ गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मम कुरु कल्याणि कान्तकान्तं सुदुर्लभम्। ॐ गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मम कुरु कल्याणि कान्तकान्तं सुदुर्लभम्। ॐ गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मम कुरु कल्याणि कान्तकान्तं सुदुर्लभम्। ॐ गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मम कुरु कल्याणि कान्तकान्तं सुदुर्लभम्। ॐ गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मम कुरु कल्याणि कान्तकान्तं सुदुर्लभम्। ॐ गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मम कुरु कल्याणि कान्तकान्तं सुदुर्लभम्। ॐ गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मम कुरु कल्याणि कान्तकान्तं सुदुर्लभम्। ॐ गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मम कुरु कल्याणि कान्तकान्तं सुदुर्लभम्। ॐ गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मम कुरु कल्याणि कान्तकान्तं सुदुर्लभम्। ॐ गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मम कुरु कल्याणि कान्तकान्तं सुदुर्लभम्। ॐ गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मम कुरु कल्याणि कान्तकान्तं सुदुर्लभम्। ॐ गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मम कुरु कल्याणि कान्तकान्तं सुदुर्लभम्। ॐ गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मम कुरु कल्याणि कान्तकान्तं सुदुर्लभम्। ॐ गौरी शङ्करार्धाङ्गी यथा त्वं
शङ्करप्रिया तथा मं कुरु कल्याणि कान्तकान्तं सुदुर्लभम्।